नमांसि। महाकविकालिदासस्य कञ्चन श्लोकम् अत्र संविभक्तुमिच्छामि। पुराणमित्येव न साधु सर्वं न चापि काव्यं नवमित्यवद्यं सन्तः परीक्ष्यान्यतरद्भजन्ते मूढः परप्रत्ययनेयबुद्धिः। यत् सर्वं पुराणं पुरातनं तत् पुरातनम् अस्ति इति कृत्वा साधु इति न मन्तव्यम्। यद्यत् पुरातनं तत् पुरातनम् अस्ति इति कृत्वा सम्यगेव भवेत् इति न चिन्तनीयम्। न चापि काव्यं नवमित्यवद्यं। यत्किमपि काव्यं नवम् अस्ति इति कृत्वा नवीनम् अस्ति इति कृत्वा तत् अवद्यं भवेत्, निन्दनीयं भवेत् इत्यपि न चिन्तनीयम्। सन्तः किं कुर्वन्ति इति चेत् परीक्ष्य अन्यतरत् भजन्ते। अनयोः मध्ये पुरातननवीनयोः मध्ये परीक्षां कृत्वा अन्यतरत् यत् योग्यं स्यात् तत् भजन्ते, तस्य अनुसरणं कुर्वन्ति। किन्तु यः तावत् मूढः सः परप्रत्ययनेयबुद्धिः भवति। परस्य यः प्रत्ययः, मनुष्यान्तरस्य यः अनुभवः तदनुगुणं स्वस्य बुद्धिं नयति। परप्रत्ययेन सः नेयः भवति, तस्य बुद्धिः नेया भवति। परस्य अनुभवेन स्वस्य कार्यं सः करोति। अतः सर्वेणापि परीक्षापूर्वकमेव निर्णयः स्वीकरणीयः इति शम्।